एक नमस्कार इमसुता श्रीरामाष्टक सुग्रीवमित्रं परमं पवित्रं सीताकलात्रं नवमे गात्रं कारुण्यपात्रं शतपात्रनेत्रं श्रीरामचन्द्रं सततं नमामि संसारसारं निगमप्रचारं धर्मावतारं कृतिभूमिभारं सदाविकारं सुखसिन्धुसारं श्रीरामचन्द्रं सततं नमामि लक्ष्मीविलासं जगतां निवासं लङ्काविनाशं भुवनप्रकाशं भूदेववासं शरदिन्दुहासं श्रीरामचन्द्रं सततं नमामि वृन्दारमालं वचने रसालं पुणैर्विशालम् रथसप्ततालं क्रव्यादिकालं सुरलोकपालं श्रीरामचन्द्रं सततं नमामि वेदान्तगानं सकलैः समानं रुतारिमानं त्रिदशप्रधानं गजेन्द्रयानं विगतावसानं श्रीरामचन्द्रं सततं नमामि श्यामाभिरामं नयनाभिरामम् गुणाभिरामं वचनाभिरामं विश्वप्रणामं कृतभक्तकामं श्रीरामचन्द्रं सततं नमामि लीलाशरीरं प्रणरङ्गधीरं विश्वैकसारं रघुवंशः हारं गम्भीरनादं चितसर्ववादं श्रीरामचन्द्रं सततं नमामि किले कृतान्तं स्वजने विनीतं सामोपगीतं मनसा प्रतीतं रागेण गीतं वचनादतीतं श्रीरामचन्द्रं सततं नमामि श्रीरामचन्द्रस्य वराष्टखं त्वं मयेन देवि मनोहरं ये पठन्ति शृण्वन्ति गुण्वन्ति भक्त्या ते स्वीयकामा प्रलभन्ति नित्यम् इति श्री शतकोटीरामचरित्रअंतर्गते रामायणे वाल्मीकिय सारकाड युद्धचरिते द्वादश अंतर्गत श्रीरामाष्टक संपूर्ण यदक्षरपद्रष्टी मान्च यत्सव क्षम्यताव रामचंद्र नमोस्कृत सद्गुरुचरणार्पणस्तू रामाष्टमेलान पक्षदली ಒಂದು ಲೈಕನ್ನು ಕೊಡಿ ಮತ್ತೆ ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡ್ಕೊಳ್ಳೋದನ್ನು ಮರಿಬೇಡಿ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು ಹಾಗೂ